सर्वेभ्यः नमो नमः। सुप्रभातं च। अद्य भारतीये नाट्यशास्त्रे कक्ष्याप्रवृत्तिधर्मिव्यञ्जकं नाम 13 अध्यायं शृणुमः। ये तु पूर्वं मया प्रोक्तास्त्रयो वै नाट्यमण्डपाः तेषां विभागं विज्ञाय ततः कक्ष्या प्रयोजयेत्। ये नेपथ्यगृहद्वारे मया पूर्वं प्रकीर्तिते तयोर्भाण्डस्य विन्यासो मध्ये कार्यः प्रयोक्तृभिः। कक्ष्याविभागो निर्देश्यो रङ्गपीठपरिक्रमात् परिक्रमेण रङ्गस्य ह्यन्या कक्ष्या भवेदिह। कक्ष्याविभागे ज्ञेयानि गृहाणि नगराणि च उद्यानारामसरिदस्त्वाश्रमा अडवी तथा पृथिवी सागराश्चैव त्रैलोक्यं सचराचरं। वर्षाणि सप्तद्वीपाश्च पर्वता विविधास्तथा अलोकश्चैव लोकश्च रसातलमथापि च दैत्यनागालयश्चैव गृहाणि भवनानि च। नगरे वा वने वापि वर्षे वा पर्वतेऽपि वा यत्र वार्ता प्रवर्तेत तत्र कक्ष्यां प्रयोजयेत्। बाह्यं वा मध्यमं वापि तथैवाभ्यन्तरं पुनः दूरं वा सन्निकृष्टं वा देशं तु परिकल्पयेत्। पूर्वप्रविष्टा ये रङ्गं ज्ञेयास्तेभ्यन्तरा बुधैः पश्चात्प्रविष्टा विज्ञेया कक्ष्या भागे तु बाह्यतः। तेषां तु दर्शनेच्छुद्यः प्रविशेद्रङ्गमण्डलं दक्षिणाभिमुखः सोऽथ कुर्यादात्मनिवेदनं। यतो मुखं भवेद्भाण्डं द्वारं नेपथ्यकस्य च सामन्तव्या तु दिक्पूर्वा नाट्ययोगेन नित्यशः। निष्क्रामे चापि यस्तत्र नरः कार्येन केनचित् स निष्क्रामेत्तु तेनैव कृतं येन निवेशनं। निष्क्रान्तोऽर्थवशाच्चापि प्रविशेद्यदि तद्गृहं यतः प्राप्तः स पुरुषस्तेन मार्गेण निष्क्रमेत्। यदप्यर्थवशाच्चैव तेनैव सह गच्छति तथैव प्रविशेद्रङ्गम् एकाकी सहितोऽपि वा। तयोश्चापि प्रविशतो कक्ष्यामन्यां विनिर्दिशेत्। परिक्रमेण रङ्गस्य त्वन्या कक्ष्या विधीयते। समश्चैसहितो गच्छेत् नीचैश्च परिवारितः। अधः प्रेषणिकाश्चापि निर्देश्या ह्यग्रतो गतौ। सैव भूमिस्तु बहुभिर्विकृष्टा स्यात् परिक्रमैः। मध्या वा सन्निकृष्टा वा तेषामेवं विकल्पयेत्। नगरे वा वने वापि पर्वते सागरेऽपि वा दिव्यानां गमनं कार्यं वर्षे द्वीपेऽपि वा पुनः आकाशेन विमानेन माययाप्यथवा पुनः विविधाभिः क्रियाभिर्वा नानार्थाभिः प्रयोगतः। नाटके छन्नवेषाणां दिव्यानां भूमिसञ्जरः मानुषैः कारणादेशां यदा भवति दर्शनं। भारते त्वथ हैमे वा हरिवर्ष इलावृते रम्ये किं पुरुषे वापि कुरुषूतरकेषु वा। दिव्यानां छन्दगमनं सर्ववर्षेषु कीर्तितं। भारते मानुषाणां तु गमनं संविधीयते।
विकृष्टं यस्तु गच्छेति देशं कार्यवशान्नरः अङ्गच्छेदे तमन्यस्मिन् निर्दिशेति प्रवेशके अह्नः प्रमाणं गत्वा तु कार्यलाभं विनिर्दिशेत् तथा लाभे तु कार्यस्य अङ्गच्छेदो विधीयते क्षणो मुहूर्तो यामो वा दिवसो वा विनाडके एकाङ्गे संविधातव्यो बीजस्यार्थवशानुकः अङ्गच्छेदे तु निर्वृत्तं मासं वा वर्षमेव वा नोर्ध्वं वर्षात् प्रकर्तव्यं कार्यमङ्गसमाश्रयम् एवं तु भारते वर्षे कक्ष्याः कार्याः प्रयोगतः मानुषाणां गति ज्ञातु दिव्यानां तां निबोधत हिमवत्पृष्ठसंस्थेतु कैलासे पर्वतोत्तमे यक्षाश्च गुह्यकाश्चैव धनदानुचराश्च ये रक्षो भूतपिशाचाश्च सर्वे हैमवता स्मृताः हेमकूटे च गन्धर्वा विज्ञेयाः साप्सरोगणाः सर्वे नागाश्च निषधे शेषवासुकितक्षकाः महामेरौ त्रयस्त्रिंशज्ञेया देवगणा बुधैः नीले तु वैढूर्यमयी सिद्धा ब्रह्मर्षयस्तथा दैत्यानां दानवानां च श्वेतपर्वत उच्यते पितरश्चापि विज्ञेयाः शृङ्गवन्दं समाश्रिताः इत्येते पर्वता श्रेष्ठा दिव्यवासा भवन्ति तेषां कक्ष्या विभागश्च जम्बूद्वीपे भवेदयम् तेषां न चेष्टितं कार्यं स्वैः स्वैः कर्मपराक्रमैः परिच्छेदविशेषस्तु तेषां मानुषलोकवत् सर्वे भावास्तु देवानां कार्या मानुषसंश्रयाः तेषां त्वनिमिषत्वत् यत् तन्न कार्यं प्रयोक्तृभिः इह भावारसाश्चैव दृष्ट्यामेव प्रतिष्ठिताः दृष्ट्या हि सूचितो भावः पश्चादङ्गैर्विभाव्यते एवं कक्ष्या विभागस्तु मया प्रोक्ता द्विजोत्तमाः पुनश्चैव प्रवक्ष्यामि प्रवृत्तीनां तु तत्क्षणम् चतुर्विधा प्रवृत्तिस्तु प्रोक्ता नाट्यप्रयोक्तृभिः आवन्दी दाक्षिणात्या च पाञ्चाली चौड्रमागधी अत्राह प्रवृत्तिरिति कस्मात् उच्यते पृथिव्यां नानादेशवेशभाषाचार वार्ताख्यापयतीति वृत्तिः प्रवृत्तिश्च निवेदने अत्राह यथा पृथिव्यां नानादेशाः सन्ति कथम् आसां चतुर्विधत्वम् उपपन्नं समानलक्षणश्चासां प्रयोगः उच्यते तत्तु सत्यम् आसां समानलक्षणः प्रयोगः किन्तु नानादेशवेशभाषाचारो लोक इति कृत्वा लोकानुमतेन वृत्तिसंश्रितस्य नाट्यस्य मया चतुर्विधत्वम् अभिहितम् भारत्यारभटी सात्वती कैशिकी चेति वृत्तिसंश्रितैः प्रयोगैः अभिहितादेशाः यतः प्रवृत्तिचतुष्टयमभिर्निवृत्तं प्रयोगश्च उत्पादितः
तत्र दाक्षिणात्यास्तावत् बहुनृत्यगीतवाद्याः कैशिकी प्रायश्चतुरमधुरललिताङ्गाभिनयः तद्यथा महेन्द्रो मलयः सह्यो मेखलः पालमञ्जरः एतेषु संश्रुता देशास्ते ज्ञेया दक्षिणापथाः कोसलास्तोसलाश्चैव कलिङ्गायवनाः खसाः द्रमिडान्ध्रमहाराष्ट्रा वानवासिकाः दक्षिणस्य समुद्रस्य तथा विन्ध्यस्य चान्तरे ये देशास्तेषु युञ्जीत दाक्षिणात्यां तु नित्यशः आवन्तिका वैदिशिकाः सौराष्ट्रा माळवास्तथा सैन्धवास्त्वथ सौवीरा आनर्थाः सार्बुदेयकाः दशार्णास्त्रैपुराश्चैव तथा वैमार्तिकावताः कुर्वन्त्यावन्तिकीमेव प्रवृत्तिं नित्यमेव तु सात्वतीं कैशिकीं चैव वृत्तिमेते समाश्रिताः भवेत् प्रयोगो नान्यत्र स तु कार्यः प्रयोक्तृभिः अङ्गावङ्गाः कलिङ्गाश्च वत्साश्चैवोढ्रमागताः पौण्ड्रा नेपालकाश्चैव ह्यन्तर्गिरबहिर्गिराः तथा प्रवङ्गमाहेन्द्रमल्लदा मल्लवर्तकाः ब्रह्मोत्तरप्रभृतयो भार्गवा मार्गवास्तथा प्राग्ज्योतिषाः पुलिन्दाश्च वैदेहास्ताम्रलिप्तकः प्राङ्गाः प्रावृतयश्चैव युञ्जन्तीहौढ्रमागधीम् अन्येऽपि देशाः प्राच्याये पुराणे सम्प्रकीर्तिताः तेषु प्रयुज्यते ह्येषा प्रवृत्तिश्चौढ्रमागधी पाञ्चाला शौरसेनाश्च काश्मीराः हस्तिनापुराः बाल्हीका शाकलाश्चैव मन्द्रकौशीनरास्तथा हिमवत् संश्रुता ये तु गङ्गायाश्चोत्तरां दिशं ये श्रुता वै जनपदास्तेषु पाञ्चालमध्यमायां तु सात्वत्यारभटी स्मृता प्रयोगस्त्वल्पगीतार्थ आविद्धगति विक्रमः द्विधा क्रिया भवत्यासां रङ्गपीठपरिक्रमे प्रदक्षिणप्रवेशा च तथा चैवा प्रदक्षिणा आवन्ती दाक्षिणात्या च प्रदक्षिणपरिक्रमे अपसव्यप्रवेशो तु पाञ्चाली चौढ्रमागधी आवन्त्यां दाक्षिणात्यायां योज्यं द्वारमधोत्तरं पाञ्चाल्याम् औढ्रमागध्यां योज्यं द्वारं तु दक्षिणम् एकीभूताः पुनश्चैताः प्रयोक्तव्याः प्रयोक्तृभिः पर्षदं देशकालो चाप्यर्थयुक्तिम् अवेक्ष्य च येषु देशेषु या पूर्वं प्रवृत्तिः परिकीर्तिता तद्वृत्तिकानि रूपाणि तेषु तज्ञः प्रयोजयेत् एकीभूताः पुनस्त्वेता नाटकादौ भवन्ति हि अवीक्ष्य वृत्तिबाहुल्यं तत्तत्कर्म समाचरेत्
प्रयोगो द्विविधश्चैव विज्ञेयो नाटकाश्रयः सुकुमारस्तथा विक्थो नाट्ययुक्तिसमाश्रयाः यत्त्वा वित्थाङ्गहारं तु छेद्यभेद्याहवात्मकं मायेन्द्रजालबहुलं पुत्तनैपथ्यसंयुतं पुरुषैर्बहुभिर्युक्तम् अल्पस्त्रीगं तथैव च सात्वत्यारभणीप्रायं नाट्यमाविद्धमेव तत् डिमः समवकारश्च व्यायोगे हा मृगौ तथा एतान्याविद्धसज्ञानि विज्ञेयानि प्रयोक्तृभिः डिम् एषां प्रयोगः कर्तव्यो देवदानवराक्षसैः उद्धताये च पुरुषाः शौर्यवीर्य बलान्विताः नाटकं सप्रकरणं भाणो वीथ्यङ्ग एव च सुकुमारप्रयोगानि मानुषेष्वाश्रितानि तु अथ बाह्यप्रयोगे तु प्रेक्षागृहविवर्जिते विदिक्ष्वपि भवेद्रङ्गं कदाचित् भर्तुराज्ञया पृष्ठे कृत्वा कुतपं नाट्यं युङ्क्ते यतो मुखं भरतः सा पूर्वा मन्दव्या प्रयोगकालेन नाट्यज्ञैः द्वाराणि षट्चैव भवन्ति चात्र रङ्गस्य दिग्भाण्डविनिश्चितानि नाट्यप्रयोगेन खलु प्रवेशे प्राच्यां प्रतीच्यां च दिशि प्रवेशः विधानमुत्क्रम्य यथात्र रङ्गे विना प्रमाणाद् विदिशः प्रयोगे द्वारं तु यस्मात् समृदङ्गभाण्डं प्राजी दिशं तां मनसाध्यवस्येत् वयोनुरूपः प्रथमं तु वेषोपेशानुरूपश्च गतिप्रचारः गतिप्रपारानुगतं च पाठ्यं पाठ्यानुरूपोऽभिनयश्च कार्यः धर्मीया द्विविधा प्रोक्ता मया पूर्वं द्विजोत्तमाः लौकिकी नाट्यधर्मी च तयोर्वक्ष्यामि लक्षणं स्वभावकर्मोपगतं शुद्धं तु विकृतं तथा लोकवार्ताक्रियोपेतम् अङ्गलीलाविवर्जितं स्वभावाभिनयस्थानं नानास्त्रीपुरुषाश्रयं यदीदृशं भवेन्नाट्यं लोकधर्मी तु सा स्मृता अधिवाक्यक्रियोपेतमधिसत्त्वादिभावकं लीलाङ्गहाराभिनयं नाट्यलक्षणलक्षितं स्वरालङ्कारसंयुक्तमस्वस्थपुरुषाश्रयं यदीदृशं भवेन्नाट्यं नाट्यधर्मी तु सा स्मृता लोके यदपि योज्यं च पदमत्रोपयुज्यते मूर्तिमत्साभिलाषं च नाट्यधर्मी तु सा स्मृता आसन्नोक्तं च यद्वाक्यं न शृण्वन्ति परस्परम् अनुक्तं श्रूयते यच्च नाट्यधर्मी तु सा स्मृता शैलायानविमानानि चर्मवर्मायुधध्वजाः मूर्तिमन्दः प्रयुज्यन्ते नाट्यधर्मी तु सा स्मृता य एकां भूमिकां कृत्वा कुर्वीतैकान्तरे परां कौशल्यादेकगत्वाद्वा नाट्यधर्मी तु सा स्मृता या गम्या प्रमदा भूत्वा गम्या भूमिषु युज्यते गम्या भूमिष्वगम्या वा नाट्यधर्मी तु सा स्मृता ललितैरङ्गविन्यासैस्तथोत्क्षिप्तपदक्रमैः नृत्यते गम्यते चापि नाट्यधर्मी तु सा स्मृता योऽयं स्वभावो लोकस्य सुखदुःखक्रियात्मकः
सोऽङ्गाभिनय संयुक्तो नाट्यधर्मी प्रकीर्तिता यश्चेतिहासवेदार्थो ब्राह्मणः काव्यसम्मतः देवमानुषप्रीत्यर्थो नाट्यधर्मी तु सांस्मृता यश्च कक्ष्या विभागोऽयं नानादेशसमाश्रयः रङ्गपीठगतः प्रोक्ता नाट्यधर्मी तु सांस्मृता नाट्यधर्मी प्रवृत्तं हि सदा नाट्यं प्रयोजयेत् न ह्यङ्गाभिनयात् किञ्चित् हृदे प्रवर्तते सर्वस्य सहजो भावः सर्वो ह्यभिनयोऽर्थतः अङ्गालङ्कारचेष्टा तु नाट्यधर्मी प्रकीर्तिता एवं कक्ष्या विभागस्तु धर्मी युक्तय एव च विज्ञेया नाट्यतत्त्वज्ञैः प्रयोक्तव्याश्च तत्त्वतः उक्तो मयेहाभिनयो यथावत् शाखाकृतो यस्तु कृतोऽङ्गहारैः पुनश्च वाक्याभिनयं यथावत् वक्ष्ये सुरव्यञ्जनवर्णयुक्तम् इति भारतीये नाट्यशास्त्रे कक्ष्या प्रवृत्तिधर्मी व्यञ्जकं नाम 14 अध्यायः 13 अध्यायः समाप्तः। धन्यवादः।